ओं नमो वेंकटेशाय यस्य निश्वसितं वेदाः यो वेदेभ्योऽखिलं जगत् निर्ममे तमहं वंदे विद्यातीर्थ महेश्वरं श्रीवारी सन्निधानमु नुंडि अहर्दिवमु सार्वजनेन श्रेयस्सुनि आकांक्षिस्तू तिरुमल तिरुपति देवस्थानमुलु श्री वेंकटेश्वर भक्ति चानल द्वारा कृष्णगिरि वेद क्रमपारायणं प्रसारं चेस्तू उन्नदि। ఈ వైదిక శబ్ద తరంగ స్పర్శనము ద్వారా మన అంతరంగము శుద్ధమవ్వాలి అని శ్రీవారిని ప్రార్థన చేద్దాం। ఈ ప్రార్థనతో ఈ రోజు ఈ పారాయణం ప్రారంభం చేస్తూ ఉన్నాం। ప్రస్తుతం పారాయణం చేస్తూ ఉన్న ప్రకరణం అగ్నిచయన ప్రకరణం। ఈ అగ్నిచయనానికి సంబంధించినటువంటి బ్రాహ్మణములు పారాయణం చేస్తూ ఉన్నాం। ఐదవ కాండ ఇందులో ఎన్ని మంత్రములు వినియుక్తములై ఉన్నాయి అలాగే ఎన్ని బ్రాహ్మణములు ఇందులో వినియుక్తములై ఉన్నాయి అనే విషయము ఈ కర్మను చూస్తే మనకి బాగా స్పష్టంగా అర్థమవుతుంది। కాబట్టి ఈ మంత్రములు బ్రాహ్మణములు యొక్క శ్రవణం వల్ల కలిగే ఫలం ఏదైతే ఉన్నదో ఆ ఫలం మనకి అందుగాక అని శ్రీవారిని ప్రార్థిస్తూ ఈ పారాయణ ప్రారంభం చేస్తూ ఉన్నా। ఓం శ్రీ గురుభ్యో నమః హరిః ఓం నమః అస్మాస్మవై పురా పురాగ్నిః అపరశుభృక్నం అపరశుభృక్నం దహతి అపరశుభృక్నమిత్యపరశుభృక్నం దహతి తత్ అస్మై ప్రయోగః ప్రయోగ ఏవ ప్రయోగ ఇతి ప్రయోగః ఏవ ఋషిః ఋషిరస్వదయత్ స్వదయద్యత్ యదగ్నే నేయామి యాని కాని యాని చ ఊర్జం క్షోఘ్నమితి రాక్షఘ్నం పశ్యతేన వై సహ రక్షాగస్య రాక్షోఘ్నం భవతి రాక్షోఘ్నమితి రాక్షఘ్నం భవత్యగ్నే జాతాద్రక్షాగుంసి రక్షాగస్య పావహంతి ఏక విగుంశతి నిర్బాధ
ृदेनाजन्म
प्रजानन् प्रजानानिति देवाजानन् प्रजाननु वाजी प्रजाननिति प्राजानन् वाच्यपि येतु येतु देवान् देवानिति देवान् उपासप्ते ते प्रदिशः सगन्धा प्रदिश इति प्रादिशः स्वधामस्मै स्वाधामस्मै यजमानाय यजमानाय धेहि धेहि इति धेहि यश्च असिवन्द्यः यश्च वाजिन् वाजिन्नाशुः आशुश्च असि मेध्यः मेध्यश्च सप्ते तैः सप्ते इष्ट्वा देवैः देवैर्वसुभिः सुभिः सजोषाः सुभिरिति वसुभिः जोषाः प्रीतम् सजोषा इति सा जोषाः प्रीतम् वह्निम् वह्निम् वहतु वहतु जातवेदाः वेदा इति जाता वेदाः तीर्णम् बर्हिः सुष्टरीमा सुष्टरीमा जुषाणा सुष्टरीमेति सुष्टरीमा जुषाणोरु पृथु प्रथमानम् प्रथमानम् पृथिव्या पृथिव्यामिति पृथिव्या देवेभिर्युक्तम् युक्तमदितिः सजोषाः योषास्योनम् सजोषा इति सा जोषाः योनम् कृण्वाना सुविदे धातु राक्विति दधातु एता ऊः सुभगाः विश्वरूपाः इति सुभगाः विश्वरूपा विश्वरूपा इति विश्वारूपाः अक्षोभिः अक्षोभिश्रयमाणाः अक्षोभिरिति पक्षाभिः श्रयमाणा उत आतैः आतैरित्यातैः विश्वासतीः कवशः शुम्भमानाः त्वारः वारो देवी देवी सुप्रायणाः प्रायणा भवन्तु प्रायणा इति सुप्रायणाः भवन्तु तरा मित्रावरुणा मित्रावरुणाचरन्ति मित्रावरुणेति मित्रावरुणाः ते मुखम् चरन्ति इति चरन्ति यज्ञानामभि संविदाने विदाने इति संविदाने सावासु हिरण्ये हिरण्ये सुशिल्पे हिरण्ये इति सुहिरण्ये शिल्पे रथस्य शिल्पे इति सुशिल्पे रथस्य यौनौ योना विहार साधयामि साधयामि इति साधयामि समावागो सरथिना सुवर्णा रथिनेति सारथिना सुवर्णा देवौ सुवर्णेति सुवर्णा देवौ पश्यन्तौ पश्यन्तौ भुवनानि भुवनानि विश्वा विश्वेति विश्वा चोदना चोदना वामाना होतारा ज्योतिः ज्योतिः प्रदिशा दिशन्ता दिशेति प्रादिशा दिशन्तेति दिशन्ता आदित्यैर्महा भारती भारती वष्टु यज्ञम् यज्ञको सरस्वती सह रुद्रैः रुद्रैर्महा वीदित्यावीडोपहूता भूता वसुभिः उपभूतेत्युपाभूता सजोषाः सुभिरिति वसुभिः सजोषा यज्ञम् सजोषा इति सा जोषाः यज्ञः देवीः अमृतेषु अमृतेषु धत्ता धत्तेति धत्ता वीरम् वीरम् देवकामम् देवकामम् जजाना देवकाममिति देवा कामम् जजान त्वष्टुः सर्वा जायते आशुः आशुरश्वः शैत्यश्वः श्वेदम् इदम् विश्वम् विश्वम् भुवनम् भुवनम् जजान जजान वहोः कर्तारम् कर्तारमिह यक्षी यक्षि होतः होतरिति होतः स्वभृतेन रत्मन्या समक्तः उपासक्त इति सम् अक्तः देवा देवामु अदृशः पाथः दुष इत्युतोषः देवलोकम् देवलोकम् प्रजानन् देवलोकमिति देवालोकम् प्रजानन् अग्निना जानन्निति प्राजानन् अग्निना हव्या स्वजितानि जितानि वक्षत हरिति वक्षत प्रजापतेस्तपसा प्रजापतेरिति प्रजापतेः तपसा वावृधानः वावृधानः सद्यः यो जातः जातोदधिषे दधिषे यज्ञम् यज्ञमग्ने इत्यग्ने कृतेन हविषा कृतेनेति स्वाहा कृतेन हविषा पुरोगाः पुरोगायाः
हि योगा इति पुरः गाः याहि साध्या साध्या हविः अनिरतन्तो देवाः देवा इति देवाः मुखा वै विष्णुमुखा इति विष्णो मुखाः देवाः देवाश्चन्दोभिः छन्दोभिरिति छन्दः लोकान् लोकानपजय्यम् अनपजय्यमभि अनपजय्यमित्यनपाजय्यम् अभ्यजयन् अजयन यत् विष्णुक्रमान् विष्णुक्रमान् क्रमते क्रमानिति विष्णु क्रमान् क्रमते विष्णुः देवा भूत्वा यजमानः यजमानश्छन्दोभिरिमान् लोभेति छन्दः लोकान् लोकानपजय्यम् अनपजय्यमभि अनपजय्यमित्यनपाजय्यम् अभिजयति यजति विष्णोः क्रमः अभिमातिहेत्यभिमातिः गायत्री गायत्री वै पृथिवी त्रैष्टुभम् त्रैष्टुभमन्तरिक्षम् अन्तरिक्षम् जागति जागति द्यौः यौरानुष्टुभिः अनुष्टुभिर्दिशः अनुष्टुभिरित्यानोऽस्तुभिः छन्दोभिः छन्दोभिरेव छन्दोभिरिति छन्दःभिः एवे मानलोकान् लोकान् यथा पूर्वम् यथा पूर्वमभि यथा पूर्वमिति यथा पूर्वमभिजयति यजति प्रजापतिः प्रजापतिरग्निम् प्रजापतिरिति प्रजापतिः सृजत सः अस्मात् सृष्टः क्रन्दति वै सः प्रियम् प्रियम् धाम वारुन्धामन्वाः अग्नेः हेत्यनु आह अग्नेरेव वैतया प्रियम् प्रियम् धाम वारुन्धे ईश्वरः परो वै एषः प्रदघः यः प्रदघ इति प्रादघः विष्णुक्रमान् क्रमान् क्रमते क्रमानिति विष्णो क्रमान् क्रमते चतसृभिः चतसृभिरिति चतसृभिः वर्तते चत्वारि छन्दागोंसि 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 खलु वै अग्नेः प्रिया तनुः प्रियामेवास्यानुवम् धनुमभि वर्तते यावर्तते दक्षिणा वर्तत इति परि आवर्तते पर्यावर्तते यावर्तते स्वम् पर्यावर्तत इति परि आवर्तते वीर्यम् वीर्यमनो पर्यावर्तते यावर्तते तस्मात् पर्यावर्तत इति परि आवर्तते दक्षिणः दक्षिणोऽर्थः आत्मनः आत्मनो वीर्यावत्तरः वीर्यावत्तरो वीर्यावत्तर इति वीर्यावतरः आदित्यस्य इत्यथो आदित्यस्यैव एवावृतम् आवृतमनु आवृतमित्यावृतम् पर्यावर्तते पर्यावर्ततेषु नश्येपम् पर्यावर्तत इति परि आवर्तते नश्येपमाजीगर्तिम् आजीगर्तिम् वरुणः गृह्णात् सः एताम् वारुणी वारुणीव पश्यत् वै सः आत्मानम् आत्मानम् वरुणपाशात् पाशादमुञ्जत् पाशादिति वरुणापाशादुञ्जत् वरुणः वै एतम् एतम् गृह्णाति गृह्णाति यः मुखाम् प्रति मुञ्जते उत मुञ्जत इति प्रति मुञ्जते तमम् तमम् वरुण तमम् वरुणपाशम् पाशमस्मद् अस्मदिति याः आत्मानम् आत्मानमेव एवैतया वरुणपाशात् पाशान्मुञ्जति पाशादिति वरुणापाशात् जत्यात्मारुषम् आरुषमीयाः गोहरति ध्रुवः अस्तिष्ठा विजाजलिः विजाजलि
चरति चाचरित्यमे चाचरहि याः प्रतिष्ठित्ये प्रतिष्ठित्ये विशः इति प्रतिष्ठित्ये विशस्त्वा सर्वाः वाञ्छन्तो वाञ्छन्ति याः विशैव वैनम् येन गोसां समर्थयति अर्थयत्यस्मिन् राष्ट्रम् राष्ट्रमधिश्रयेति याः राष्ट्रम् राष्ट्रमेव एवास्मिन् राष्ट्रम् राष्ट्रज्ञो स्यात् मनसाध्याये राष्ट्रम् राष्ट्रमेव भवति अग्रे बृहन्नुषसा ऊर्ध्वः अस्थादिग्रम् अग्रमेव वैनम् येन गो समानाना करोति निर्जग्मिवान् तमसः यग्मिवानिति निःग्मिवान् इति याः तमः एवास्मान् मादपाहन्ति ज्योतिषा ज्योतिषात् याः ज्योतिः ज्योतिरेवास्मिन् अस्मिन् दधाति चतसृभिः चतुर्भिः साधयति चतसृभिः साधयति चत्वारि छन्दांसि छन्दांसि छन्दोभिः छन्दोभिरिति छन्दः छन्दसा छन्दसोत्तमया छन्दसेत्यदि छन्दसा तमया वष्मायेत्युदमयाष्मै एषा छन्दसायत् यदि छन्दाः वर्ष्मा छन्द इत्यदि छन्दः वैनम् समानाना करोति सद्वति सद्वति भवति सद्वति सत्त्वम् सत्त्वमेव सत्त्वमिति सत्त्वमेवैनम् येनं गमयति वात्सप्रेण सप्रेणोपा सप्रेणेति वात्सप्रेण उपतिष्ठते एतेन एतेन वै वत्सप्रीः सप्रीर्भालन्दनः प्रीरिति वत्सप्रीः भालन्दनोऽग्नेः प्रियम् प्रियम् धाम ेन एतेन प्रियम् प्रियम् धाम रन्ध एकादशम् एकादशम् भवति भवत्येकथा एकथेत्येकाधा यजमाने वीर्यम् दधाति स्तोमेन वै देवाः अस्मिन्नल्लोके लोक आर्ध्नुवन् ध्रुवन् छन्दोभिः भिरमुष्मिन् छन्दःमस्य स्तोमस्येव खलु खलु वै एतत् एतत् रूपम् यद् वात्सप्रम् वात्सप्रयद् वात्सप्रमिति वात्सप्रम् वात्सप्रेण वात्सप्रेणोपतिष्ठते सप्रेणेति वात्सप्रेण प्रतिष्ठत इमम् प्रतिष्ठत इत्युपातिष्ठते इममेव तेन लोकम् लोकमभिजयति यद् विष्णुक्रमान् क्रमते क्रमाणि विष्णोक्रमान् एवमेव देवतैः लोकम् लोकमभिजयति पूर्वेद्युः पूर्वेद्युः प्रामदीयामत्युत्तरेद्युः वेद्युरुपातिष्ठते तस्मात् मात्योगे न्यासाम् प्रजानाम् मनः प्राजाना क्षेमे मे न्यासान् तस्मात् मात्यायावरः वरः क्षेम्यस्य क्षेम्यस्येषे तस्मात् मात्यायावरः वरः क्षेम्यम् क्षेम्यमध्यवस्यति अवस्यति मुष्टि अवस्यतीत्यधि अवस्यति करोति इति मुष्टि करोति वाचम् वाचम् यच्छति यज्ञस्य यज्ञस्य धृत्यै इति धृत्यै पते अन्नस्य दैत्यन्न पते अन्नस्य अग्निः अन्नपतिः अन्नपतिः सह अन्नपतिरित्यन्नापतिः
अन्नम प्रयच्छति शुष्मिणः ऊर्जम् ऊर्जन्नः विपदे चतुष्पदे चतुष्पद इति चतुःपदे आशिषमित्याशिषमेवैतामाशास्ते शास्त्र उतुल्वाश्वे देवाः इति याः प्राणाः वै इति प्राणाः वै विश्वे देवाः प्राणैः देवाणैः प्राणैः एनमुत यच्छते यच्छतेऽग्ने परन्तु परन्तु चित्तिभिः चित्तिभिरिति चित्तिभिः यस्मै एवैनम् चित्ताय चित्तायोद्यच्छते यच्छते तेन यच्छत इत्यतो यच्छते नैवैनम् येन गोसं समर्थयति अर्थयति चतसृभिः चतुर्भिरिति चतसृभिः आसादयति चत्वारि छन्दांसि छन्दोभिः छन्दोभिरेवालोभिरिति छन्दःभिः एवादिच्छन्दसा छन्दसोत्तमया छन्दसेत्यपि छन्दसा या वर्ष्मा समयेत्युत्तमया वै एषा छन्दसा छन्दसा यत् छन्दाः छन्दा वर्ष्मा छन्दा इत्यदि छन्दाः वर्ष्मैव वैनम् येन गो समानानां करोति सत्वती भवति सत्वतीति सत्वती सत्त्वं सत्त्वमेव इति सत्त्वम् एवैनम् एनं गमयति गमयति प्राग्ने ज्योतिष्मा ज्योतिष्मानुयाहि याः ज्योतिः ज्योतिरेव एवास्मिन् किं दधाति तनुवा वै एषः एष हि नस्ति स्त्रियं यमो हि नस्ति अस्ति मादिमोतीः तनुवा प्रजाः प्रजा इति प्राजाः प्रजाभ्यः एव प्रजाभ्य इति प्राजाभ्यः वैनम् येन गोशमयति रक्षागोसि रक्षागोसि वै एतत् एतद् यज्ञम् यज्ञगोसचन्द्रे यत् नः उत्सर्जति यत्यक्रन्दत् उत्सर्जतीत्युत् सर्जति क्रन्दति यनो वाः रक्षसा रामपहत्यै अपहत्या अनसा अपहत्या इत्यपाहत्यै अनसा वहन्ति अपचितिम् अपचितिमेव अपचितिमित्यपाचितिम् एवास्मिन् दधाति दधाति तस्मादनस्वी अस्वी च अतिथीनामपचिततमौ अपचिततमापचितमाचिततमावित्यपचिता तमौ अपचितिमान् भवति अपचितिमानित्यपचिति मान भवति यः एवम् एवं वेदा एत समिधाग्निम् समिधेति सम् इधा दुवस्यतेति कृतानुषिक्ता अनुषिक्तामपसिते अनुषिक्तामिति कृता अनुषिक्ता अपसिते समिधम् अपसित इत्यवासिते समिधमा समिति संविधम् आदधाति यथा यथा तिथये आगताय आगताय सर्पिष्पद आयेत्यागताय सर्पिष्पदादित्यम् आदित्यम् क्रियते क्रियते तादृग एव तत् गायत्र्या गायत्र्या ब्राह्मणस्य ब्राह्मणस्य गायत्रः गायत्रो हि ब्राह्मणः ब्राह्मणस्तृष्टुभारादन्यस्य अजन्यस्यत्र इष्टुभः इष्टुभो हि राजन्यः अंसुभस्मादित्यपसु अस्मा प्रायशयति एषयत्
अप्सु योनिः अप्सु योनिरित्य अप्सु योनिः अग्निः अग्निस्वाहा योनिम् योनिं गमयति दिसृभिः दिसृभिः प्राभिरिति दिसृभिः प्रवेशयति त्रिवृद्वै त्रिवृद् अग्निः यावान् यावानेव अग्निः अग्निस्तम् प्रतिष्ठां गमयति मिति प्रतिष्ठां गमयति परा ज्ञान एव
संज्ञान इति संज्ञाने एव संज्ञानम् संज्ञानगुहि ज्ञानमिति सं ज्ञानम् एतत् एतत् पशूनाद्या वा पृथिवी या वा पृथिवी सह या वा पृथिवी दिद्या वा पृथिवी आस्तान्ते यदि दिदे यदि अब्रूता यदि इदिवि यदि अब्रूता मस्तु वा नौ सह यज्ञियम् यज्ञियमिति यत् अनुष्याः अनुष्या यज्ञियम् यज्ञियम् चंद्रमसि कृष्णमुष्णमूषान् ओषान् निवपन् नदः निवपन्निति निवपन् ध्यायेत्यावा पृथिव्यो विश्वामित्रस्य सूक्तम् विश्वामित्रस्येति विश्वामित्रस्य सूक्तमिति सूक्तम् एतेन एतेन वै विश्वामित्रः विश्वामित्रोऽग्नेः विश्वामित्रः अग्नेः प्रियम् प्रियम् धाम वारुन्धारुन्धाग्नेः एवैतेन प्रियम् प्रियम् धाम वारुन्धे छन्दोभिः छन्दोभिरिति छन्दःभिः देवाः सुवर्गम् सुवर्गम् लोकम् वर्गमिति सुवहागम् लोकमायन् चतस्रः प्राचीः दधाति चत्वारि छन्दागोंसि छन्दोभिः छन्दोभिरेवाभिरिति छन्दःभिः एव तत् यजमानः सुवर्गम् वर्गम् लोकम् सुवर्गमिति सुवहागम् लोकमेति एतेषागो सुवर्गम् सुवर्गम् लोकम् वर्गमिति सुवहागम् लोकम् यतान् दिशः समम् लीयन्त लीयन्त ते द्वे पुरस्तात् द्वे पुरस्तात् समीची उपामीची इति समीची उपादधत द्वे पश्चाभे इति द्वे समीची चेताभिः इति समीची याभिर्वै ते दिशः मोहन मोहन यत् द्वे पुरस्तात् द्वे पुरस्तात् समीची उपदधाति इति समीची उपदधाति द्वे उपादधाति पश्चाद्वेयति द्वे समीची समीची इति समीची विधृत्यै अथो भृत्या इति विधृत्यै पशवः इत्यथो वै छन्दागोंसि पशो एवास्मै समीचः दधाति आत्यष्टौपादधाति अष्टाक्षराक्षरा गायत्री अक्षरेत्यष्टा अक्षरा गायत्री गायत्रः निर्यावानो देवाग्निः स्तम् चिनुते अष्टौ अष्टावुपाधाति आत्यष्टाक्षराक्षरा गायत्री अष्टाक्षरेत्यष्टा अक्षरा गायत्री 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 सुवर्गम् वर्गम् लोकम् वर्गमिति सुवहागम् लोकमञ्जसा सुवर्गस्य वर्गस्य लोकस्य लोकस्येति सुवहागस्य लोकस्य प्रज्ञात्यै त्रयोदश ज्ञात्यादिति प्राज्ञात्यै त्रयोदश लोकम् पृणा त्रयोदशेति त्रयः दश पृणा उपलोकम् पृणा इति लोकम् पृणाधाति ज्ञात्येकविघोषतिः विघोषतिः सम् एकविघोषतिरित्येक विघोषतिः पद्यन्ते यन्ते प्रतिष्ठा वै निष्ठेति प्रतिष्ठा एकविघोषः एकविघोषः प्रतिष्ठा घोष इत्येका विघोषः निष्ठाकारः पत्यः
यदतो नो नमाप्याय हरि वर्धमानः यदास्तोद्रुभ्यो महि गोत्रारुजासि भूयिष्ठभाजो अधते स्याम ब्रह्म प्रावारिष्मतन्नो माहासीत् ॐ शान्ति शान्ति शान्तिः श्रियः कान्ताय कल्याणनिधये निधयेऽर्थिनाम् श्रीवेङ्कटनिवासाय श्रीनिवासाय मङ्गलम्।